श्रीमद् वाल्मीकि रामायणं अयोध्याकाण्डं पञ्चविंशः सर्गः कौसल्यया सविस्तरं कृतप्रयाणमङ्गलशासनो रामस्तच्छरणावभिवाद्य सीतां द्रष्टुं तदा वास जगाम सा विनीयतमायासम् उपस्पृश्य जलं शुचि चकार माता रामस्य मङ्गलानि मनस्विनी न शक्यते वारयितुं गच्छेदानीं रघुतम शीघ्रं च विनिवर्तस्व वर्तस्व च सतां क्रमे यं पालयसि धर्मं त्वं प्रीत्या च नियमेन च स वै राघवशार्दूल धर्मस्त्वामभिरक्षतु येभ्यः प्रणमसे पुत्र देवेष्वायतनेषु च ते च त्वामभिरक्षन्तु वने सह महर्षिभिः यानि दत्तानि तेऽस्त्राणि विश्वामित्रेण धीमता तानि त्वामभिरक्षन्तु गुणैः समुदितं सदा पितृशुश्रूषया पुत्र मातृशुश्रूषया तथा सत्येन च महाबाहो चिरं जीवाभिरक्षितः समित्कुशपवित्राणि वेद्यश्चापच्छायतनानि च स्थण्डिलानि च विप्राणां शैलावृक्षाक्षुपा हृदाः पतङ्गाः पन्नगा सिंहास्त्वां रक्षन्तु नरोत्तम स्वस्ति साध्याश्च विश्वे च मरुतश्च महर्षिभिः स्वस्ति धाता विधाता च स्वस्ति पूषा भगोर्यमा लोकपालाश्च ते सर्वे वासवप्रमुखास्तथा ऋतवश्च ते सर्वे मासा संवत्सरा क्षपाः दिनानि च मुहूर्ताश्च स्वस्ति कुर्वन्तु ते सदा श्रुतिस्मृतिश्च धर्मश्च पातु त्वां पुत्र सर्वतः स्कन्दश्च भगवान् देवः सोमश्च बृहस्पतिः स्कन्दश्च भगवान् देवः सोमश्च सबृहस्पतिः सप्तर्षयो नारदश्च ते त्वां रक्षन्तु सर्वतः ते चापि सर्वतः सिद्धा दिशश्च सदि गीश्वराः सदिग्गीश्वराः स्तुता मया वने तस्मिन् पान्तु त्वां पुत्र नित्यशः शैलाः सर्वे समुद्राश्च राजा वरुण एव च द्योरन्तरिक्षं पृथिवी वायुश्च सचराचरः नक्षत्राणि च सर्वाणि ग्रहाश्च सह दैवतैः अहोरात्रे तथा सन्ध्ये पान्तु त्वां वनमाश्रितं ऋतवश्चापि षट्चान्ये मासा संवत्सरास्तथा कलाश्च काण्टाश्च तथा तव शर्म दिशन्तु ते महावनेऽपि चरतो मुनिवेशस्य धीमतः तथा देवाश्च दैत्याश्च भवन्तु सुखदा सदा राक्षसानां पिशाचानां रौद्राणां क्रूरकर्मणां क्रव्यादानां च सर्वेषां मा भूत् पुत्रकथे भयं प्लवगा वृश्चिकादंशा मशकाश्चैव कानने सरीसृपाश्च कीटाश्च मा भूवन् सहने तव महाद्विपाश्च सिंहाश्च व्याघ्रारुक्षाश्च दंष्ट्रिणः महिषा शृङ्गिणो रौद्रान् ते द्रुहन्तु पुत्रक द्रुह्यन्तु पुत्रक महिषा शृङ्गिणो रौद्रान् ते द्रुह्यन्तु पुत्रक नृमांसभोजना रौद्राये चान्ये सर्वजातीयाः मा च त्वां हंसिषु पुत्र मया सम्पूजितास्त्विह आगमास्ते शिवा सन्तु सिद्ध्यन्तु च पराक्रमाः सर्वसम्पत्तयो राम स्वस्ति मा गच्छ पुत्रक
स्वस्तिते स्वान्तरिक्षेभ्य पार्थिवेभ्यः पुनः पुनः सर्वेभ्यश्चैव देवेभ्यो ये च ते परिपन्तिनः शुक्रमे सोमश्च सूर्यश्च धनतोतयमस्थता पान्तु त्वामर्चिता राम दण्डकारण्यवासिनम् अग्निर्वायुस्थता धूमो मन्त्राश्चर्षि मुखच्युताः अपस्पर्शनकाले तु पान्तु त्वां रघुनन्दन सर्वलोकप्रभुर्ब्रह्मा भूतकर्तृत्वदर्शयः ततर्षयः ये च शेषासुरास्ते तु रक्षन्तु वनवासिनम् इति पाल्यैः सुरगणान् गैन्दश्चापि यशस्विनी स्तुतिभिश्चानुरूपाभिरा आनर्चायतलोचना ज्वलनं समुपादाय ब्राह्मणेन महात्मना हावयामास विधिना राममङ्गलकारणात् घृतं श्वेतानि माल्यानि समिधश्चैव सर्षपान् उपसम्पादयामास कौसल्या परमाङ्गना उपाध्याय सविधिना हुत्वा शान्तिमनामयं हुतः व्यावशेषेण बाह्यं बलिमकल्पयत् मधुदध्यक्षत घृतैः स्वस्ति वाच्यं द्विजास्ततः वाचयामास रामस्य वने स्वस्त्यर्चन अयनक्रियां स्वस्त्ययनक्रियां ततस्तस्मै द्विजेन्द्राय राममाता यशस्विनी दक्षिणां प्रददौ काम्यां राघवं चेदमब्रवीत् यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभव तत्ते भवतु मङ्गलं यन्मङ्गलं सपर्णस्य विनता कल्पयत् पुरा अमृतं प्रार्थयानस्य प्रार्थयानस्य अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम् अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत् अदितिर्मङ्गलम् प्रादत्तत्ते भवतु मङ्गलं त्रिविक्रमान् प्रक्रमतो विष्णोरतुलय तेजसः यदासीन्मङ्गलं राम तत्ते भवतु मङ्गलं ऋषयः सागराद्वीपा देवालोकादिशाश्चताः मङ्गलानि महाबाहो दिशन्तु शुभमङ्गलम् इति पुत्रस्य शेषाश्च कृत्वा शिरसि भामिनी गन्धैश्चापि समालभ्य राममायतलोचना औषधीं च सुसिद्धार्थां विशल्यकरणीं शुभां चकार रक्षां कौसल्या मन्त्रैरभिजाप च उवाचापि प्रहृष्टेव साधुकवशवर्तिनी वाङ्मात्रेण न भावेन वाचा संसञ्जमानया आनम्य मूर्ध्नि चाघ्राय परिष्वज्य यशस्विनी अवदत् पुत्रमिष्ठार्थो गच्छ राम यथा सुखम् अरोगं सर्वसिद्धार्थम् अयोध्यां पुनरागतम् पश्यामि त्वां सुखं वत्स संधितं राजवत्स्मसु प्रणष्ट दुःख संकल्पा हर्ष विद्योतितानना द्रक्ष्यामि त्वां वनात् प्राप्तं पूर्णचन्द्रमिवोदितम् भद्रासनगतं राम वनवासादिहागतं द्रक्ष्यामि च पुनस्त्वां तु तीर्णवन्तं पितुर्वचः
मङ्गलैरुपसम्पन्नो वनवासादिहागतः वद्वाश्रममनित्यं त्वं कामान् संवर्धयाहि भोः मयार्चिता देवगणा शिवादयो महर्षयो भूतगणासुरोरगाः अभिप्रयातस्य वनं चिराय ते हितानि काङ्क्षन्तु दिशश्च राघव अतीव चाश्रुप्रतिपूर्णलोचना समाप्य च स्वस्यनयनं यथाविधि अतीव चाश्रुप्रतिपूर्णलोचना समाप्य च स्वस्त्ययनं यथाविधि प्रदक्षिणं चापि चकार राघवं पुनः पुनश्चापि निरीक्ष्य सस्वजे तया हि देव्या च कृतप्रदक्षिणो निपीड्य मातुश्चरणौ पुनः पुनः जगाम सीतानिलयं महायशा स राघव प्रज्वलितस्तया श्रिया इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे पञ्चविंशः सर्गः।